अथ नवमः सर्गः। एवमुक्ता तु कैकेयी कोपेन ज्वलितानना दीर्घमुष्णं विनिस्वस्म मन्थरामिदमब्रवीत्। अद्य राममितक्षिप्रं वनं प्रस्थापयाम्यहं यौवराज्ये च भरतं क्षिप्रमेवाभिषेचये। इदं त्विदानीं सम्पश्यकेनोपायेन मन्थरे भरतः प्राप्नुयात् राज्यं न तु रामः कथञ्चन। एवमुक्ता तु तया देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत्। हन्तेदानीं प्रवक्ष्यामि कैकेयीं श्रूयतां च मे यथा ते भरतो राज्यं पुत्रः प्राप्स्यति केवलम्। किं न स्मरसि कैकेयी स्मरन्ती वा निगूहसे यदुच्यमानमात्मार्थं मत्तस्त्वं श्रोतुमिच्छसि। मयोच्यमानं यदि ते श्रोतुं चन्दो विलासिनी श्रूयतामभिदास्यामि श्रुत्वा चापि विमृश्यताम्। श्रुत्वैवं वचनं तस्यां मन्थरायास्तु कैकेयी किञ्चिदुत्थाय शयनास्तुस्तीर्णादिदमब्रवीत्। कथय त्वं ममोपायं केनोपायेन मन्थरे भरतः प्राप्नुयात् राज्यं न तु रामः कथञ्चन। एवमुक्ता तया देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ति कुब्जा वचनमब्रवीत्। तव दैवासुरे युद्धे सह राजर्षिभिक्पतिः अगच्छ त्वामुपादाय देवराजस्य साख्यकृतो दिशमास्ताय वै देवि दक्षिणां दण्डकान् प्रति। वैजयन्तमिति ख्यातं पुरं यत्र तिमित्वजः ससंवर इति ख्यातः शतमायो महासुरः ददौ शक्रस्य सङ्ग्रामं देवसङ्घैरनिर्जितः। तस्मिन् महति सङ्ग्रामे पुरुषान् क्षतविक्षतान् रात्रौ प्रक्षुब्धान् घ्नन्ति स्मरतरसासाध्यतराक्षसाः। तत्राकरोन्महायुद्धं राजा दशरथस्तथा असुरैश्च महाबाहुशस्त्रैश्च सकलीकृतः। अपवाक्य त्वया देवि सङ्ग्रामान् नष्टचेतनः तत्रापि वीक्षतः शस्त्रैः पतिस्ते रक्षितस्त्वया। तुष्टेन तेन दत्तौ ते त्वौ वरौ सुभदर्शनी सत्वयोक्तः पतिर्देवि यथेष्टेयं तदा वरौ गृह्णीयामिति तत्तेन तदेत्युक्तं महात्मना। अनभिज्ञाह्यहं देवि त्वयैव कथिता पुरा कथैषा तव तु स्नेहान् मनसा धार्यते मया रामाभिषेकसंभारान् निगृह्य विनिवर्तय। तौ वरौ याच भर्तारं भरतस्याभिषेचनं प्रव्राजनं तु रामस्य त्वं वर्षाणि चतुर्दश कि वर्षाणि रामे प्रव्राजिते वनं। प्रजाभावगतस्नेहः स्थिरः पुत्रो भविष्यति क्रोधागारं प्रविश्याद्य क्रुद्धे वा स्वपते सुते शेष्वानन्तर्हितायां त्वं भूमौ मलिनवासिनी मा स्मैनं प्रत्युदीक्षेधा मा चैनमभिभाषदाः। रुदन्ती चापि तं दृष्ट्वा जगत्यां शोकलालसा दयिता त्वं सदा भर्तुरत्र मे नास्ति संशयः। त्वत्कृते स महाराजो विषेदपि हुतासनं न त्वां क्रोधयितुं शक्तो न क्रुद्धां प्रत्युदीक्षितुं। तव प्रियार्थं राजा हि प्राणानपि परित्यजेतु।
न ह्यतिक्रमितुं शक्तस्तव वाक्यं महीपतिः मन्दस्वभावी भूत्यस्व सौभाग्यफलमात्मनः मणिमुक्तं सुवर्णानि रत्नानि विविधानि च दद्यात् सरथो राजा मान्मतीषु मतिं कृताः यौ तौ देवासुरे युद्धैव युद्धे वरौ दशरथो ददातु तौ स्मारय महाभागे सोऽर्थो मात्वामतिक्रमेतु यदा तु ते वरं दद्या स्वयमुत्थाप्य राघवः व्यवस्थाप्य महाराजं तमिमं वृणुयावरं रामं प्रव्राजयारण्ये नववर्षाणि पञ्च च भरतक्रियतां राजा पृथिव्याः पार्थिवर्षभा चतुर्दश हि वर्षाणि रामे प्रव्राजिते वनं रूढश्च कृतमूलश्च शेषं स्थास्यति ते सुतः रामप्रव्राजनं चैव देवि याचस्वतं वरम् एवं सिद्ध्यन्ति पुत्रस्य सर्वार्थास्तव भाविनी एवं प्रव्राजितश्चैव रामो भविष्यति भरतश्च कतमित्रस्तव राजा भविष्यति येन कालेन रामश्च वनात् प्रत्यागमिष्यति तेन कालेन पुत्रस्ते कृतमूलो भविष्यति सुगृहीतमनुष्यश्च सुहृद्भिक्सार्थमात्मवान् प्राप्तकालं नु मन्येऽहं राजानं वीतसाध्वसां रामाभिषेकसङ्कल्पानि गृह्य विनिवर्तयाम् अनर्थबद्धरूपेण ग्राहिता सा ततस्तया हृष्टा प्रतीता कैकेयी मन्थरामिदमब्रवीत् सा हि वाक्येन कुब्जायाः किशोरीरीवोत्पदं गता कैकेयी विस्मयं प्राप्ता परमदर्शना कुब्जे त्वां नाभिजानामि श्रेष्ठाभिदायिनीं पृथिव्यामपि कुब्जानामुत्तमा बुद्धिनिर्णये त्वमेव तु ममार्तेषु नित्ययुक्ता हितैषिणी नाहं समवबुद्ध्येयं कुब्जे राज्ञश्चिकीर्षितं सन्ति दुःसंस्थिताः कुब्जा वक्राः परमदारुणाः त्वं पद्ममिव वातेन सन्नता प्रियदर्शना उरस्तेऽभिनिविष्टं वै यावत् स्कन्धा समुन्नतम् अतस्ताश्चोदरं सातं सुनाभमिव लज्जितम् परिपूर्णं तु जघनं सुपीनौ च वयोधरौ विमलेन्दुसमं वक्त्रमघोराजसि मन्दरे जघनं तव निर्घुष्टं रसनादामशोभितं जङ्के वृषमुपन्यस्ते पादौ चाप्यायतावुभौ त्वमायताभ्यां शक्तिभ्यां मन्दरीक्षौमवासिनी अग्रतो मम गच्छन्ति राजहंसीव भाससे आसन्याः संपरे मायाः सहस्रमसुराधिपे सर्वास्त्वयि निविष्टास्ता भूयश्चान्याः सहस्रशकां तवेदं स्थगुयदीर्घं रणकोणमिवायतं मतयक्षत्रविद्याश्च मायाश्चात्र वसन्ति ते अत्र ते प्रतिमोक्षामि मालां कुब्जे हिरण्मयीम् अभिषिक्ते च भरते राघवे च वनं गते जात्येन च सुवर्णेन सुविष्टप्तेन मन्दरे लब्धार्था च प्रतीता च लेपयिष्यामि ते स्तगो मुखे च तिलकं चित्रं जातरूपमयं शुभं कारयिष्यामि ते कुब्जे शुभान्याभरणानि च परिधाय शुभे वस्त्रे देवदेव चरिष्यसि चन्द्रमाह्वायमानेन मुखेन प्रतिमानना
गमिष्यसि गतिं मुख्यां गर्वयन्ति द्विषज्जने तवापि कुब्जायाः सर्वाभरणभूषिताः पादौ परिचरिष्यन्ति यदैव त्वं सदा मम इति प्रशस्यमाना सा कैकेयीमिदमब्रवीत् शयानां शयने शुभ्रे वेद्यामग्निशिखामिव गतोदके सेतुबन्धो न कल्याणि विधीयते उत्तिष्ठ कुरु कल्याणं राजानमनुदर्शय तथा प्रोत्साहिता देवी गता मन्तरया सखा क्रोधागारं विशालाक्षी सौभाग्यमदगर्विता अनेकशतसाहस्रं मुक्ताहारं वराङ्गना अवमुश्च वरार्काणि शुभान्याभरणानि च ततो कैवोपमा तत्र कुब्जा वाक्यवशं गतां संविश्य भूमौ कैकेयी मन्दरामिदमब्रवीत् इह वामामृतां कुब्जे नृपाया वेदविष्यसि वनं तु राघवे प्राप्ते भरत प्राप्स्यति क्षितिं न सुवर्णेन मे हर्यतो न रत्नैर्न च भूषणैः एष मे जीवितस्यान्तो रामो यत्यभिषिच्यते अतो पुनस्तां महिषीं महीक्षितो वचोभिरत्यर्धमहापराक्रमैः उवाच कुब्जा भरतस्य मातरं हितं वचो राममुपेत्य चाहितं प्रपश्यते राज्यमिदं हि राघवो यदि ध्रुवं त्वं ससुधा च तप्स्यसि अतो हि कल्याणि यतस्वतस्तथा यथा सुतस्ते भरतोऽभिषेक्ष्यति तथाति विद्ता महिषी तु कुब्जया समागता वागीषुभिर्मुहुर्मुहुः विधाय हस्तौ हृदयेति विस्मिता सशंस कुब्जां कुपिता पुनः पुनः यमस्य वामां विषयं गतामितो निशाम्य कुब्जे प्रतिवेदयिष्यसि वनं गते वा सुचिराय राघवे संवृत्तकामो भरतो भविष्यति अहं कि वै नास्तरणानि न स्रजो न चन्दनं नाञ्चनपानभोजनं न किञ्चिदिच्छामि न चेह जीवितं न चेदितो गच्छति राघवो वनम् अथैतदुक्त्वा वचनं सुदारुणं निधाय सर्वाभरणानि भाविनीम् असंवृतामस्तरणेन मेदिनीं तथातिशिष्ये पतितेव किन्नरीम् उदीर्न संरम्भत तमोभृताननां तदावमुक्तोत्तममाल्यमूल्यभूषणां नरेन्द्रपत्नी विमना बभूवसां तमोभृता द्यौरिव मग्नतारकाम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये अयोध्याकाण्डे 9मः सर्गः।